श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः। अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु बालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः। नीलांशु क्रोधनो रौद्रो दीर्घश्चमश्रुश्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौरेच्छाया सुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे। दशास्तु च गते शौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे। विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत्
पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः। दत्त्वा राज्ञे वरः कामं सनिरस्तान्तर्दधे तदा। इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः। अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु। कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतम्। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः। शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः। नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा। शशी मरुत्कुबेरश्च ईशानः सुरात्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयता राज्येश्वराज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुद्रः कामरूपः कामदोरभिनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शरीरे पीडा तस्य विनश्यति। जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे। दशास्तु च गते सौरे तदा स्तवमिमं पठेत्।
पूजयेद्येह शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं सनिरस्तान्तरदधे तदा इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः। अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चरप्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु बालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः। नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुद्रः कामरूपः कामदोरभिनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं
कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां नरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेस्तरः दत्त्वा राज्ञे वरः कामं सनिरस्तान्तरदधे तदा इति श्री भविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्री शनैश्चरस्तवराजस्तोत्रम् विनियोगः। अस्य श्री शनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशु क्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः
क्रिया सिन्धुर्नीलाञ्जन यच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां नरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं सनिरस्तान्तरदधे तदा इति श्रीभविष्यपुराणे श्नैश्चरस्तवराजः सम्पूर्णः। श्रीश्नैश्चरस्तवराजस्तोत्रम् विनियोगः अस्य श्रीश्नैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता श्नैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरक्षेमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः
आदित्य भयदाता च मृत्युरादित्य नंदनः शतभेदृक्षयदयिता त्रयोदशी तिथि प्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभु शमी पुष्प प्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रिया सिन्धुरनीलाञ्जन कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमी पुष्पाक्षताम्बरे विधाय लोह प्रतिमां नरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थश्च प्रत्यक्षो भूच्छरेस्तरः दत्त्वा राज्ञे वरः कामं सा सनिरस्तान्तर्दधे तदा इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशु क्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः
तुष्टो रुद्र कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभु समीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुरनीलाञ्जनयच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या समीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं शनिरस्तान्तरदधे तदा इति श्री भविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्री शनैश्चरस्तवराज स्तोत्रम् विनियोगः अस्य श्री शनैश्चरस्तवराजस्य सिन्धुद्वीप ऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा
शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्र कामरूपः कामदो रविनन्दनः ग्रहपीडाहर शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुरनीलाञ्जनयच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं सनिरस्तान्तरदधे तदा इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चरप्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः
नीलांशु क्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मंदो मंदगति खंजो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रवि शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहो क्रांतो नैऋत्यस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रिया सिन्धुर्नीलाञ्जनयच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां नरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेस्तरः दत्त्वा राज्ञे वरः कामं सा सनिरस्तान्तरदधे तदा इति श्री भविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्री शनैश्चरस्तवराज स्तोत्रम् विनियोगः अस्य श्री शनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः
शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशु क्रोधनो रौद्रो दीर्घश्चमश्रुष्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं शनिरस्तान्तरदधे तदा इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरक्षेमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु
ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतम्। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौर्यः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः। शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः। नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुश्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा। शशी मरुत्कुबेरश्च ईशानः सुरात्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयता राज्येश्वराज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्ना शौरेच्छाया सुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शरीरे पीडा तस्य विनश्यति। जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे। दशास्तु च गते सौरे तदा स्तवमिमं पठेत्। पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे। विधाय लोह प्रतिमां नरो दुःखद्विमुच्यते। वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्य पार्थश्च प्रत्यक्षो भूच्छरेश्वरः। दत्त्वा राज्ञे वरः कामं सा सनिरस्तान्तर्दधे तदा। इति श्री भविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्री शनैश्चरस्तवराज स्तोत्रम्। विनियोगः। अस्य श्री शनैश्चरस्तवराजस्य सिन्धुद्वीप ऋषिः। गायत्री छन्दः। आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु
बालं छाया सुतोवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुश्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपते प्रभुः शमीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना शौरेच्छाया सुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे दशास्तु च गते शौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या शमीपुष्पाक्षताम्बरे विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छरेश्वरः दत्त्वा राज्ञे वरः कामं सा शनिरस्तान्तरदधे तदा इति श्रीभविष्यपुराणे शनैश्चरस्तवराजः सम्पूर्णः। श्रीशनैश्चरस्तवराजस्तोत्रम् विनियोगः अस्य श्रीशनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः
गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारदुवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरक्षेमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु बालं छाया सुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं स्नैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौर्यः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षोर्दुर्नीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मासङ्गात्रस्तु शुष्को घोरो भयानकः। नीलांशुक्रोधनो रौद्रो दीर्घश्चमश्रुश्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहो क्रान्तो नैऋत्यस्तथा शशी मरुत्कुबेरश्च ईशानः सुरात्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयता राज्येश्वराज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुद्रः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभेदृक्षयदयिता त्रयोदशितिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्या भयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनयच्छत्कविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्ना सौरेच्छाया सुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शरीरे पीडा तस्य विनश्यति जन्मलग्ने स्थितार्वापि गोचरे क्रूरराशिगे। दशास्तु च गते सौरे तदा स्तवमिमं पठेत् पूजयेद्येह शनिं भक्त्या समीपुष्पाक्षताम्बरे। विधाय लोह प्रतिमां दरो दुःखद्विमुच्यते वाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः
स्तवं निशम्य पार्थश्च प्रत्यक्षो वोच्छरेस्तरः दत्त्वा राज्ञे वरः कामं सा सनिरस्तान्तरदधे तदा। इति श्रीभविष्यपुराणे श्रेयश्चरितवराजः सम्पूर्णः।